रेकॉर्डिंग कर लिया सुन। नमो नमः। अहम डॉक्टर संबित महापात्रः अद्य ब्रह्मलक्षण विचारः इति विषयम् आधारीकृत्य स्वमतम् उपस्थापयामि। सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे। ओम शांति शांति शांति। अद्य वयम् अद्वैत वेदांत शास्त्रस्य अतीव महत्वपूर्णं विषयं जानीमः यद्भवति ब्रह्मलक्षण विचारः इति। तत्र ब्रह्मलक्षण विचारे पदद्वयं वर्तते, ब्रह्मः तद् लक्षणंश्च इति। तर्हि ब्रह्म विषये तु बहूनि शास्त्राणि अद्वैत वेदांत शास्त्रं तु तत्तु परिचयं प्रदास्यति, परन्तु सामान्येन वक्तुं शक्यते यत् ब्रह्मः नाम ब्रह्मणः स्वरूपं किमस्ति इत्युक्ते सत्यं ज्ञानम् अनन्तं ब्रह्मः, सच्चित् आनन्दस्वरूपः ब्रह्मः इति। ब्रह्म नित्यं चैतन्यस्वरूपं सर्वव्यापकम् अद्वितीयं तत्त्वं ब्रह्मणः वास्तविकं स्वरूपं वाचा तु अवाच्यं मनसापि अगम्यं च। अतः शास्त्रकारः ब्रह्मणः बोधनार्थं तद्ज्ञापनार्थं लक्षणम् इति उपायं स्वीकुर्वन्ति। तत्र अथात ब्रह्म जिज्ञासा इति सूत्रे ब्रह्म जिज्ञासितव्यम् इति प्रतिपादितं। तदनन्तरं ब्रह्मणः यदा जिज्ञासा इति कर्तव्यम् इति प्रतिपादितं तदानीं मुमुक्षुकामाः मुमुक्षुपुरुषस्य एतत् जिज्ञासा भवति यद् वस्तुतः ब्रह्मणः लक्षणं किम्, ब्रह्मणः स्वरूपं किम्, एतत् सर्वं पुनः कथयितुं द्वितीयसूत्रं सूत्रयति सूत्रकारः जन्माद्यस्य यतः इति सूत्रं। तत्र जन्माद्यस्य यतः सूत्रे ब्रह्मणः लक्षणं तत्र प्रतिपादितम्। अस्तु, अत्र तावत् लक्षणशब्दस्य को अर्थः, द्वितीयं भवति लक्षणं। तर्हि लक्षणशब्दस्य कः अर्थः इत्युक्ते लक्ष्यते अनेन इति लक्षणम् इति वक्तुं शक्यते, अथवा लक्षणं नाम भेदबोधकं चिह्नम् इति। येन चिह्नेन कस्यचित् वस्तुनः अन्येभ्यः भेदं ज्ञायते तत् किं भवति, लक्षणम् इति पदेन अभिधीयते। तर्हि लक्षणस्य लक्षणं किम् उच्यते, लक्ष्यते अनेन इति लक्षणम् इति व्युत्पत्ति अनुसारेण अव्याप्ति अधिव्याप्ति असंभव दोषत्रय रहित एव धर्मलक्षणम् इति पदेन उच्यते। तर्हि एते त्रयाः के, अव्याप्तिः अधिव्याप्तिः असंभवः, एतत्तु भवति वस्तुतः दोषः त्रयः। यत्र कुत्राचित् किमपि लक्षणं क्रियते चेत् एतद् दोषत्रय रहित यदि भवति तदानीं तत् लक्षणं निकृष्टलक्षणं वा सम्यक् लक्षणम् इति व्यवदिश्यते। अथवा असाधारण धर्म प्रतिपादकं वाक्यं लक्षणम् इत्यापि वक्तुं शक्यते। असाधारण धर्मः यथा गौः धर्मः, गलकम्बल विशिष्टत्वं गौः धर्मः, तादृशः धर्मः गौत्वजातेः अतिरिक्त कुत्रापि न प्राप्यते। तद् गौत्वः एव गौत्वजातेः असाधारण धर्मः। तत् एतादृशः असाधारण धर्म प्रतिपादकं यद्वाक्यं भवति तद्भवति लक्षणम् इति। तर्हि एतद्यद्दोषत्रयं भवति तदग्रे एकैकं चर्चा कुर्मः। तत्र लक्षणे वस्तुतः दोषत्रयः विचारः इति। लक्षणं यदि सम्यक् न भवति तर्हि तत्र त्रयाणां दोषाणां मध्ये एकः न्यूनातिन्यूनं भवत्येव। तत् किं भवति, अव्याप्तिः अधिव्याप्तिः असंभवः इति। अत्र व्याप्तिः, अत्र पुनः व्याप्तिः, तत्र व्याप्ति नाम सहचर्य नियमः यद् न्यायशास्त्रे व्याप्तिः तद अत्र व्याप्तिः न, अपि तु किमस्ति, अत्र व्याप्तिः भवति वृत्तित्वं सर्वत्र सद्भावः व्याप्नुवत्वं वा इति व्याप्तिपदेन अभिधीयते। अर्थात् लक्षणरूपेण उक्तधर्मः लक्ष्यस्य संपूर्ण विस्तारे सर्वस्मिन् लक्षण व्यक्तो वर्तते वा न इति अत्र व्याप्ति शब्दस्य तात्पर्यम्। किमुच्यते, वस्तुतः लक्षणरूपेण उक्तधर्मः यस्य कस्यापि किमपि लक्षणं क्रियते तस्य धर्मत्वविषये असाधारण धर्मत्वविषये यदा कथनं क्रियते तदानीं तद् लक्ष्यपदार्थस्य संपूर्ण विस्तारे, तद् लक्ष्यपदार्थस्य संपूर्ण देशे तद्वा संपूर्ण लक्ष्य व्यक्तोः
वर्तते वा न इति यद अत्र व्याप्ति शब्दस्य किं भवति अर्थः भवति। भवतु तर्हि प्रथमः दोषः भवति अव्याप्तिः, द्वितीयः भवति अतिव्याप्तिः, एवं च भवति तृतीयः भवति असम्भवः। एकैकं पुनः चर्चा कुर्मः। तर्हि प्रथमः दोषः भवति अव्याप्तिः दोषः। तद् अव्याप्तिः दोषः। यद् न व्याप्तं तत् किं भवति अव्याप्तिः इति भवति। यद् लक्षणं लक्ष्यैकदेशे क्वचित् प्राप्यते सर्वत्र न तत् किं भवति अव्याप्ति दोषः। यथा गौः लक्षणम् इदानीं क्रियते, गौः नाम तदानीं लक्षणमुच्यते सावलेयत्वं गौः लक्षणम् इति। सावलेयत्वं नाम किं चित्रवर्णत्वं यः भवति सः कः भवति गौः भवति इति गौः लक्षणम् अस्माभिः क्रियते। तदानीं लक्षणं किमस्ति अतिव्याप्ति दोषस्य? यद् लक्षणं लक्ष्यैक एकदेशे क्वचित् प्राप्यते, तत्र चित्रवर्णत्वं यद् गौः लक्षणम् अस्माभिः कृतं क्वचित् स्थलेषु प्राप्यते, क्वचित् स्थले तु नैव प्राप्यते। अतः सर्वत्र न तत् किं भवति अव्याप्तिः दोषः भवति। पुनः एकवारं वदामि, यत् लक्षणं लक्ष्यैकदेशे, यद् लक्षणम् इत्युक्ते गौः लक्षणम् अस्माभिः क्रियते, गौः लक्षणं किं भवति सावलेयत्वं गौः लक्षणं लक्ष्यैक एकदेशे क्वचित् प्राप्यते, लक्ष्यैकदेशे नास्ति इति न, लक्ष्यैकदेशे तु वर्तते एव, परन्तु कुत्रचित् गौः किं प्राप्यते न चित्रवर्णत्वं प्राप्यते, कुत्रचित् नैव दृश्यते। अतः उच्यते लक्ष्यैकदेशे क्वचित् प्राप्यते सर्वत्र न प्राप्यते, तद्भवति अव्याप्ति दोषः। अर्थात् लक्ष्यैकदेशः वृत्तित्वम् अव्याप्तिः दोषः। अनन्तरं द्वितीय दोषः भवति अतिव्याप्तिः दोषः। अतिव्याप्तिदोषः नाम किं? न तत्र अव्याप्तिः एके देशमेवं व्याप्तम्, अत्र किं भवति तद्देशे तु वर्तते एव, अपि तु पुनः किं भवति अन्यस्मिन् एव लक्ष्यपदार्थे अपि तत् प्राप्यते, लक्ष्यः नेत अलक्ष्ये अपि तत् प्राप्यते, तदेवं किं भवति अतिव्याप्तिः दोषः। इदानीं किं क्रियते लक्षणरूपेण यदुक्तं, लक्षणरूपेण किमुक्तं न गौः लक्षणम् इदानीम् उच्यते शृङ्गित्वं गौः लक्षणं, लक्षणरूपेण किमुक्तं शृङ्गित्वं गौः लक्षणं। तर्हि शृङ्गित्वविशिष्टः यत् धर्मः किं भवति लक्ष्यात् भिन्नः। लक्ष्यात् इत्युक्ते गौः लक्ष्यं भवति, लक्ष्यपदार्थे तु शृङ्गित्वम् अस्ति एव, परन्तु लक्ष्यभिन्नः अलक्ष्ये अपि गच्छति। लक्ष्यभिन्न अलक्ष्ये कुत्र गच्छति न महिषीः बलिबद्ध इत्यादि जात्यादि अवच्छिन्नेषु अपि किं प्राप्यते न शृङ्गित्वम् इति धर्मः प्राप्यते। अतः एतादृशः दोषः किं भवति तद् अतिव्याप्तिः दोषः भवति। अर्थात् अलक्ष्ये लक्षणवृत्तित्वम्, अलक्ष्यः इत्युक्ते अस्माकं लक्ष्यं तु भवति गौः, परन्तु अलक्ष्यः कुत्र न महिषिः बलिर्बद्ध इत्यादिषु अवच्छिन्नेषु अपि किं भवति तद् शृङ्गित्वम् इति विशिष्टं यत् लक्षणं क्रियते तत् तत्रापि गच्छति। अतः गौः इति यत् लक्षणं कृतं शृङ्गित्वं गौः लक्षणम्, एतत् लक्षणं किं भवति अतिव्याप्तिदोषेण दूषितः भवति। अनन्तरम् अन्तिमदोषः भवति असम्भवः दोषः इति। तर्हि असम्भवः नाम न सम्भवः असम्भवः इत्युक्ते एकसभत्वं गौः लक्षणम्। इदानीं किमुच्यते एकसभत्वं गौः लक्षणं, प्रथमे लक्षणं कृतं तदपि न जातं, द्वितीयमपि न जातं, तर्हि किं वक्तुं शक्यते एकसभत्वं गौः लक्षणम् इति उच्यमाने सति किं भवति एकसभत्वं तु गौत्वः कुत्रापि न प्राप्यते। लक्षणरूपेण यदुक्तं लक्षणरूपेण किमुक्तम् एकसभत्वं गौः लक्षणम् इति उक्तं, तद लक्ष्यमात्रे लक्ष्यः कः न गौः, लक्ष्यमात्रे न कुत्रापि प्राप्यते। तर्हि कुत्र प्राप्यते न अश्वः, एकसभत्वविशिष्टयुक्तः कः भवति न अश्वः, तत् एकसभत्वं क्या भवति न गोत्वः अतिरिक्त्य किं भवति अश्वजातेः तत् प्राप्यते। अतः एतादृशः लक्षणं यदि क्रियते तर्हि तत्र कः दोषः भवति न असम्भवः दोषः भवति। अतः लक्षणरूपेण उच्यते लक्ष्यमात्र आवृत्तित्वम् असम्भवः इति दोषत्रयः लक्षणे वस्तुतः भवति।
यदि दोषत्रय रहितं भवति यत्किमपि वा लक्षणम् अस्माभिः क्रियते तदानीं किं भवति तद् निकृष्टलक्षणम् अथवा दोषत्रय रहितं धर्मलक्षणम् इति लक्षणं सम्यक् रूपेण वक्तुं शक्यते। तर्हि गौः लक्षणं किं वा वक्तुं शक्यते? न उच्यते शासनादिमत्वं गौः लक्षणम् अथवा गलकम्बल विशिष्टत्वं किं भवति? गौः लक्षणं भवति। यत्र गले किं भवति? कम्बलसदृशाः यद् भवन्ति तत् कुत्र प्राप्यते? तत् केवलं कुत्र प्राप्यते? गोत्वजातिः एव प्राप्यते। अतः एतादृशः लक्षणं किं भवति? न सम्यक् लक्षणम् इदं वक्तुं शक्यते। अतः उक्तं दोषत्रयित लक्षणम् एव लक्षणमिति पदेन विधीयते। तद् न अलक्ष्ये गच्छति, न लक्ष्यैक एकदेश वर्तते, न वा लक्ष्ये सर्वथा असंभवति। अतः दोषत्रय रहितं सम्यक् लक्षणं वक्तुं शक्यते। इदानीं प्रकृतम् अनुसरामः। वस्तुतः अस्माकं विचारः वर्तते ब्रह्मलक्षणविचारः। तत्र वेदान्त सारे विषयपरिच्छेदे उक्तं ब्रह्मणः लक्षणं तद्भवति स्वरूपलक्षणम् एवं च तटस्थ लक्षणम्। स्वरूपं लक्षणम् एवं च तटस्थ लक्षणम्। स्वरूपं नाम स्वरूपमेव लक्षणं स्वरूपलक्षणं। तटस्थ लक्षणं नाम आगंतुक धर्म द्वारा व्यावर्तकं यत् लक्षणं भवति तद्भवति तटस्थ लक्षणम्। अग्रे एकैकं पुनः विचारं कुर्मः। तर्हि प्रथमः तावत् स्वरूपलक्षणम्। स्वरूपलक्षणम् इति यथा लक्षणं प्रथमलक्षणं भवति तदेव तस्य पदस्यापि अर्थः तथैव भवति। स्वरूपमेव लक्षणं स्वरूपलक्षणं। कथं? न यथा यस्य स्वरूपं भवति, यथा यादृशः स्वरूपं वर्तते तादृश स्वरूपस्य एव तथैवं कीर्तनम् इति यद्भवति तद्भवति स्वरूपलक्षणम्। तर्हि ब्रह्मणः स्वरूपलक्षणं किं? न उच्यते सत्यं ज्ञानम् अनन्तं ब्रह्म आनन्दो ब्रह्मेति व्यजानात्। तर्हि ब्रह्मणः सत्यत्वं ज्ञानत्वम् अनन्तत्वम् आनन्दत्वं च ब्रह्मणः स्वकीयम् एवं स्वरूपम्। ब्रह्मणः वास्तविकं स्वरूपं किम् इत्युक्ते सत्स्वरूपं, चित्स्वरूपं, आनन्दस्वरूपं, ज्ञानस्वरूपं, अनन्तस्वरूपम् इत्यादि यद् ब्रह्मणः वास्तविकं स्वरूपं वर्तते। तर्हि एतादृशलक्षणस्य वस्तुतः आवश्यकता का? एतेन ब्रह्मणः पारमार्थिकं सत्यस्वरूपम् एव प्रकाश्यते। यावत्पर्यन्तं ब्रह्मज्ञानं कर्तुम् अहम् इच्छामि चेत् कः ब्रह्मः, कीदृशः तद्ब्रह्मः, कथं वा तत् प्राप्तुं शक्नोमि, सः कः इत्यादि मनसि बहुभिः प्रश्नाः उदेति। अतः तस्य लक्षणं ज्ञायते तत् सत्यस्वरूपं, तत् ज्ञानस्वरूपं, तत् अनन्तस्वरूपम् इत्यादि। तर्हि एतेन ब्रह्मणः किं प्राप्तुं शक्यते? पारमार्थिकं सत्यस्वरूपम् एवं प्रकाश्यते। अत्र आध्यात्मविद्यायां स्वरूपलक्षणे एव ब्रह्मणः पारमार्थिकत्वं सिद्ध्यति। अतः ब्रह्मणः प्रथमलक्षणं भवति स्वरूपलक्षणं। यस्य स्वरूपं वर्तते, ब्रह्मणः यथा स्वरूपं वर्तते, शास्त्रेषु यथा निर्दिष्टं वर्तते तदेवं तस्य लक्षणं भवति। तत् लक्षणं भवति स्वरूपलक्षणम् इति। अनन्तरं द्वितीयं लक्षणं भवति ब्रह्मणः तटस्थलक्षणम्। तत्र परिभाषायाम् उक्तं यावल्लक्षैकाकाल अनवस्थितत्वे सति यद्व्यावर्तकं तत् तटस्थलक्षणम्। इतोपि एवमपि वक्तुं शक्यते यद् लक्षणम् अथवा यत् चिह्नं वर्तते अन्यस्मात् लक्ष्यं व्यावर्तयति, अन्यस्मात् लक्ष्यं व्यावर्तयति, किन्तु लक्ष्य अवस्थितिकालपर्यन्तं तत्र न भवति, तद्भवति तटस्थलक्षणम्। एकवारं पश्यामः। यथा भवति काकवत् देवदत्त गृहम्। यः कश्चित् कुत्रचित् देवदत्तस्य गृहं प्रति सः गन्तुकामाः सन्ति। सः कुत्रचित् गतवान्, सः आपणे किं पृष्टवान् न देवदत्तस्य गृहः कुत्र इति, देवदत्तस्य गृहः कुत्र इति। तदानीम् आपणस्थपुरुषः वदति काकवत् पश्यतु तत्र कः अस्ति, काकः दृश्यते वा? काकः दृश्यते। तर्हि यत्र काकः उपविशति तदेव देवदत्तस्य गृहम् इति।
तर्हि किमुच्यते यद् लक्षणं चिह्नं चिह्नम् अस्माभिः किं प्रयुक्तं काकः इति चिह्नं प्रयुक्तम् अन्यस्मात् लक्ष्यं व्यावर्तयति तत्र केवलं देवदत्तस्य गृहं नास्ति अपि तु बहवः जनानां तत्र गृहं वर्तते अन्यस्मात् लक्ष्यं व्यावर्तयति व्यावर्तयति इत्युक्ते देवदत्तगृहात् तत् पृथं करोति किन्तु लक्ष्य अवस्थितिकालपर्यन्तं कः न यावत्पर्यन्तं देवदत्तः गृहः सः न प्राप्तं तावत्पर्यन्तं तु तत्र काकः न उपविशति काकः तु एकं स्थानं परित्यक्त्वा पुनः अन्यस्मिन् स्थाने उपविशति यदि अन्यस्मिन् स्थाने उपविशति चेत् तदेव देवदत्तस्य गृहं वा न तत् देवदत्तगृहं नास्ति अतः उच्यते किन्तु लक्ष्य अवस्थितिकालपर्यन्तं तत्र न भवति काकः तत्र न भवति तद्भवति किं भवति तद्भवति तटस्थ लक्षणम् इदानीं काकवद्देवदत्तगृहम् अथवा पृथिव्याः गन्धलक्षणम् इति गन्धवत्वेन पृथिवी जलादिभ्यः पृथक् ज्ञायते तत्र शास्त्रे यत् जन्माद्यस्य यतः इति सूत्रे आचार्यशङ्करसभाष्ये उक्तं यस्मात् सर्वज्ञात् सर्वशक्तेः कारणात् जगतः जन्मस्थितिभङ्गः भवन्ति तद् ब्रह्मः इति वाक्येन ब्रह्मणः तटस्थलक्षणं निर्दिष्टम् तत्र एतादृशवाक्यस्य भाष्यकारस्य वाक्यस्य वस्तुतः आधारवाक्यः किं भवति इति उच्यते यतो वा इमानि भूतानि जायन्ते ये न जातानि जीवन्ति यत् प्रयत्नि क्षम्यताम् यतो वा इमानि भूतानि जायन्ते ये न जातानि जीवन्ति यत् प्रयत्नम् अभिशंविशन्ति तद् विजिज्ञासस्व तद् ब्रह्मः इति अत्र किं निर्दिष्टं यतो वा इमानि भूतानि जायन्ते येन सकाशात् इमानि भूतानि जायन्ते येन सकाशात् अस्माकं वर्तमानिकः स्थितिः भवति यत् प्रयत्नम् अभिशंविशन्ति यस्यः अस्माकं स्थितिः वर्तते तद् अनन्तरकाले पुनः कुत्र अभिनिविशन्ति न तत्रैव यत्र अभिनिविशन्ति तद्भवति तद् जिज्ञासः अस्माभिः कर्तव्यं तद्भवति ब्रह्मः तद् विजिज्ञासस्व तत् किं भवति ब्रह्मः भवति अतः यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयत्नम् अभिशंविशन्ति तद् विजिज्ञासस्व तद् ब्रह्मः इति ब्रह्मणः किं भवति तटस्थ लक्षणं भवति इदानीं स्वरूपलक्षणं तथा तटस्थलक्षणम् इति सामान्येन तुलनात्मकं विवेचनं कुर्मः तर्हि ब्रह्मणः स्वरूपलक्षणम् उक्तं न स्वरूपं ब्रह्मणः निजस्वरूपम् एवं तद् लक्षणं तत् कथं तत् किमस्ति शास्त्रीय उदाहरणं किं भवति सत्यं ज्ञानम् अनन्तं ब्रह्म सच्चित् आनन्दः ब्रह्म तत्र लौकिकदृष्टान्तः वर्तमान सन्दर्भे यदि वदामः चेत् किं भवति यथा अग्नेः उष्णता तस्य स्वभावः एव अग्निः यद् उष्णता भवति तत्तु कस्य स्वभावः भवति अग्नेः एव स्वभावः न तु पृथक् कुत्रचित् प्राप्यते तत् स्वभावः कुत्रचित् पृथक् कर्तुमपि न शक्यते तद्भवति तस्यः स्वरूपं तदेव तस्यः अपि किं भवति लक्षणं भवति तदेव सत्यस्वरूपं ज्ञानस्वरूपं अनन्तस्वरूपं यत् कः भवति ब्रह्मः भवति एतादृशः यत् सत्यं ज्ञानम् अनन्तम् एतादृशः लक्षणः कुत्रचित् अन्यत्र नैव प्राप्यते अतः तत् केवलं कुत्र प्राप्यते ब्रह्मणि एव प्राप्यते अतः ब्रह्मण लक्षणं स्वरूपलक्षणं भवति सत्यं ज्ञानम् अनन्तं ब्रह्मः तर्हि वास्तविकं फलं किं वस्तुतः किं सिद्ध्यति एतादृशलक्षणेन वस्तुनः पारमार्थिकं सच्चित् आनन्दस्वरूपं साक्षात् प्रकाश्यते पूर्णं स्वरूपज्ञानं प्राप्तुं शक्नुमः तत्र प्रयोगक्षेत्रं कुत्र भवति न आध्यात्मविद्या परमार्थदृष्ट्याः एतादृशलक्षणस्य किं क्रियते प्रयोगः क्रियते एतादृशः तटस्थलक्षणम् आगन्तुकधर्मद्वारा व्यावर्तकं यद् लक्षणं भवति तद्भवति तटस्थलक्षणं यथा कुत्र निर्दिष्टं कुत्र जन्माद्यस्य यतः इति सूत्रे तद् निर्दिष्टं तस्य लौकिकदृष्टान्तः यथा काकवद्देवदत्तगृहम् इति दृष्टान्तः प्रदत्तं तथा अन्य अपि बहवः दृष्टान्तं दातुं शक्यते यथा गृहद्वारे नामपट्टिका दृष्ट्वा गृहस्वामी परिचयो भवति यदा कस्यापि गृहं गच्छामश्चेत् तदानीं किं भवति गृहद्वारे तस्य नामफलकं भवति
तत्र नामफलकं दृष्ट्वा गृहस्वामी परिचयो भवति, गृहस्वामिनः परिचयः भवति, न एतद् गृहं कस्य न देवदत्तस्य गृहम् इति परिचयः भवति, किन्तु सा पट्टिका स्वामिनः स्वरूपं न भवति, सा पट्टिका स्वामिनः स्वरूपं कदापि न प्रदर्शयति इति तद्भवति तटस्थलक्षणं। केवलम् अस्तित्वस्य सम्बन्धस्य निर्णयो भवति कुत्र तटस्थलक्षणे। अतः स्वरूपज्ञानं तु न भवति इति ध्येयम्। तत्र स्वरूपं ज्ञानं कदापि तटस्थलक्षणे भवितुं न अर्हति। कुत्रचित् एतद् यत् कर्णसंस्कुल्य त्यजन्तु, केवलम् अस्तित्वस्य एव सम्बन्धस्य निर्णयो भवति, स्वरूपज्ञानं तु न भवति इति ध्येयम्। तत्र अत्र प्रयोगः क्षेत्रं किमिति उच्यते? व्यवहारः। व्यवहारकाले एतादृशः सर्वत्र अस्माभिः अपि प्रयोगः क्रियते, अहं तटस्थः भवामि, सर्वत्र अहं तटस्थ भवामि, एतादृश बहवः जनाः दार्शनिकजनाः प्रयोगः क्रियन्ते। एवं च एतत् सर्वदर्शनसम्मतमपि भवति। तर्हि स्वरूपलक्षणं त्रिकालोऽपि अबाधितं वस्तुतः स्वभावभूतम् एव। त्रिकालोऽपि अबाधितं यद्भवति तद्भवति स्वरूपलक्षणं कस्य? ब्रह्मणः एव। न तो गोत्व इत्यादि जाते हैं त्रिकाल अबाधित्वं तम नास्ति, ब्रह्मणः यत् स्वरूपं त्रिकाल अबाधितत्वं वर्तते। तत्र तटस्थलक्षणे किं भवति? व्यवहारकाले तत् किं भवति? उपयुक्तं भवति, किन्तु वस्तुतः स्वभावं कदाचित् न प्रकाश्यते। तात्पर्यं किं भवति? स्वरूपलक्षणं वस्तुनः सत्यमेव प्रकाशति। स्वरूपलक्षणं किं प्रकाशयति? वस्तुनः सत्यत्वम् एवं प्रकाशयति। तटस्थलक्षणं तु किं करोति? केवलं ब्रह्मचिह्नद्वारा व्यवहारार्थं परिचायकं भवति, वास्तविकस्वरूपं न प्रकाशयति तटस्थलक्षणे। अतः तटस्थलक्षण तथा स्वरूपलक्षण अनयोः एता सामान्य एव भेदः। अनन्तरं निष्कर्षे ब्रह्मणः यद् लक्षणम् एतावत्पर्यन्तम् अस्माभिः चर्चा कृतं तद्वस्तुतः द्विविधं भवति। किं भवति? न स्वरूपलक्षणम् एवं च तटस्थलक्षणं च। स्वरूपलक्षणेन ब्रह्मणः पारमार्थिकं सत् चित् आनन्दस्वरूपं सत् चित् ज्ञानस्वरूपम् इति प्रकाश्यते। तटस्थलक्षणेन जगत्कारणत्वद्वारा व्यवहारिकदृष्ट्या ब्रह्मणः परिचयः भवति इति ब्रह्मलक्षणविचारः। नमो नमः।